मधुकैटभारेः सव्येतराक्षिपरितोषिणि पद्मिनीड्ये नाथानुबद्धभुवनावनबद्धदीक्षे प्रत्यक्षदैवतरमे तव सुप्रभातम्। छायेऽखिलाश्रितवरप्रदकल्पकल्पे विश्वाप्तधामनिलयामलदिव्यभासे आयाहि शीघ्रमघनाशिनि संश्रितानाम् श्रीसूर्यदैवतरमे तव सुप्रभातम्। प्रेम्णा परम्पति पुरस्कृतिमश्नुवाने नव्याब्जरागसहजन्म मनोज्ञकाञ्च्या शोभाम् विधायिनि उषे गगने पृथिव्याम् प्रत्यक्षदैवतरमे तव सुप्रभातम्।